अशेषं शस्त्रपाणयः गाढरात्रारणे हन्युः तन्मे सेवति रम्भवेत् यदि माम प्रतीकारम् अशेषं शस्त्रपाणयः गाढरात्रारणे हन्युः तन्मे सेवति रम्भवेत् श्लोक नंबर 47 संजय उवाच एवम् उक्त्वा अर्जुनः संखे रथोपश्च उपाविशत् विषजडशरं चापं शोकशं विद्यमानसः संजय उवाच एवम् उक्त्वा अर्जुनः संखे रथोपश्च उपाविशत् विषजडशरं चापं शोकशं विद्यमानसः हरे कृष्ण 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 हरे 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 राम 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 हरे हरे।